नियतिकृत नियम रहिताम ह्लादैकमयीमनन्य परतंत्राम नवरस रुचिराम निर्मितिम आदधति भारती कवेर्जयति। अतीते दिने अप्रस्तुत प्रश्न अतीते दिने समासोक्ति ही अलंकारः विचारितः तत्र दृष्टम यत् श्लिष्ट विशेषण माहात्म्यात् प्रस्तुते अप्रस्तुतस्य व्यवहारस्य व्यंजनया प्रतीतिः भवति। तत्र विशेषण पदम उपलक्षणम वर्तते कार्यस्य लिंगस्य चापि एवं समासोक्ति समयर्यत्र कार्यलिंग विशेषणैः व्यवहार समारोपः प्रस्तुतेन्यस्य वस्तुनः एवं समानेन कार्येन समानेन लिंगेन समानेन विशेषणेन च प्रस्तुते वर्ण्यमाने पदार्थे अप्रस्तुत व्यवहारस्य आरोपः व्यंजनया प्रतीतिः समासोक्तिः उच्यते इति विचारितम्। अद्य अग्रे निदर्शनायाः अलंकारस्य अवसरः वर्तते। तत्र निदर्शनायाः लक्षणम् उच्यते निदर्शना अभवन् वस्तु संबंधः उपमा परिकल्पकः। यत्र वस्तुनोः संबंधः द्वयोः पदार्थयोः वाक्यार्थयोः वा संबंधः अभवन् अनुपपद्यमानः उपमा परिकल्पकः भवति। तत्र निदर्शनालंकारः अत्र वस्तु शब्देन अर्थः गृहीतः सोऽर्थः पदार्थः अपि भवति वाक्यार्थः अपि भवति। तर्हि द्वयोः पदार्थयोः द्वयोः वाक्यार्थयोः वा बोध्यमानः संबंधः यदि न भवति न संगच्छते अनुपपद्यते स अनुपपद्यमानः संबंधः उपमायां पर्यवस्यति उपमायाः बोधकः भवति। एवं वक्तुं शक्यते यत् वस्तुनोः पदार्थयोः वाक्यार्थयोः वा
अनुपपद्यमानः बाध्यमानः उपमा बोधकः संबंधः निदर्शना उच्यते। अभवन् इति पदेन अनुपपद्यमानः बाध्यमानः द्वयोः पदार्थयोः द्वयोः वाक्यार्थयोः वा यः संबंधः प्रतीयते तयोः संबंधस्य प्रतीतिः स्वविश्रांता न भवति, प्रतीत्यन्तरं जनयति। यथा गंगायां घोषः इत्यत्र प्रवाहाधिकरणकः घोषः इति बोधस्तु भवति, किंतु अयं बोधः स्वस्मिन् न विश्राम्यति प्रत्यक्षादि प्रमाण विरोधात्। तथैव प्रमाणांतर विरोधेन बाध्यमानः द्वयोः पदार्थयोः द्वयोः वाक्यार्थयोः वा संबंधः यदि उपमायां पर्यवस्यति, उपमायाः परिकल्पकः उपमायाः सादृश्यस्य बोधकः भवति, तर्हि एतादृशः संबंधः निदर्शना उच्यते। काव्य प्रकाशकृता निदर्शनायाः यल्लक्षणं प्रोक्तम् तस्य परिष्कारः पंडितराजेन रसगंगाधरे कृतः उपात्तयोः अर्थयोः औपम्य पर्यवसायी आर्थाभेदः निदर्शना उच्यते इति। औपम्य बोधकः अनुपपद्यमानः वस्तुद्वय संबंधः निदर्शना इति लक्षणं पर्यवस्यति। निदर्शना इति शब्दस्य योगार्थं वदति मम्मटः निदर्शनं दृष्टान्तकरणम्। अस्मिन् अलङ्कारे दृष्टान्तस्य करणं भवति, उदाहरणीकरणं भवति। प्रकृतः वर्ण्यमानः यः पदार्थः अथवा वाक्यार्थः तत्र दृष्टान्तरूपेण कश्चन अन्यः वर्ण्यते। तो दृष्टान्तकरणं दृष्टान्तस्य करणं। दृष्टान्त शब्दस्य अर्थः भवति दृष्टः अन्तः निर्णयः यस्मिन् स दृष्टान्तः। अंत शब्दः अत्र निर्णय पर्यायः। यत्र धूमः तत्र वह्निः
अत्र दृष्टान्तः महानसः भवति। महानसे वह्नि धूमयोः सम्बन्धः यः वर्तते स निश्चितः भवति। अतः महानस पदार्थः दृष्टान्तः अत्र वह्नि धूमयोः सम्बन्धस्य अन्तः निश्चयः दृष्टः भवति। अत्रापि अलङ्कारे किञ्चित् उदाहरणं प्रदर्श्यते येन प्रकृतस्य निश्चयः भवति। निदर्शनं दृष्टान्त करणम्। अत्र निदर्शना इति यत् नाम वर्तते तत्र युच् प्रत्ययः भावे वर्तते। न्यास श्रन्थो युच्। अत्र हि निदर्शनं भवति। अतः निदर्शनं निदर्शना अथवा निःशेषं दर्शनं साक्षात्कार कल्पः निश्चयः यत्र भवति सा निदर्शना। तो निदर्शना इति पदे युच् यः वर्तते सः मम्मटानुसारेण भावे वर्तते। तस्य एव युचः विवरणं वर्तते ल्युट् प्रत्ययेन दृष्टान्त करणम्। टीकाकाराः लिखन्ति अत्र दृष्टान्त करणम् अत्र भावे ल्युट् वर्तते। तो निदर्शना अलंकारः भवति अयम्। तर्हि निष्कर्षः कः जातः? द्वयोः पदार्थयोः वाक्यार्थयोः वा अनुपपद्यमानः औपम्यबोधकः सम्बन्धः निदर्शना। तत्र क्वचित् वाक्यार्थयोः द्वयोः तादृशः सम्बन्धः औपम्य पर्यवसायी भवति। क्वचन च द्वयोः पदार्थयोः तादृशः सम्बन्धः औपम्ये सादृश्ये पर्यवस्यति। तत्र वाक्यार्थयोः प्रतिपाद्यते। क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितिर्षुः दुस्तरं मोहात् उडुपेनास्मि सागरम्। अत्र रघुवंश पद्ये महाकवि कालिदासः
स्वकीयम् अहंकारं परिहर्तुं वदति। सूर्यप्रभवः वंशः क्व वर्तते? सूर्यवंशे कियन्तः राजानः अभवन्? कियन्ति कियन्ति तेषां चरितानि आसन्। एकस्यैव राज्ञः चरितस्य वर्णनं दुष्करं वर्तते। मया तु रघुवंशस्यैव वर्णनं संकल्पितं वर्तते। एतन्मदीयम् अज्ञानं वर्तते। तो सूर्य प्रभवः वंशः, सूर्यः वर्तते प्रभवः उद्भवस्थानम्, यस्य स वंशः तत्कुलम् प्रभवति अस्मात् इति प्रभवः। उद्भवस्थलं सूर्यप्रभवः वंशः क्व वर्तते? क्वच अल्प विषया मम मतिः अस्ति, मम बुद्धिः वर्तते। अल्पाः विषयाः यस्याः सा अल्प विषया अल्प प्रमेया, मम मतिः अल्पं जानाति। वर्णयितुं तु इच्छति बहु विषयम् अपार विषयम् सूर्यवंशम्। पुनः उत्तरार्धे उच्यते मोहात् अज्ञानात् यहं दुस्तरं सागरं दुःखेन तर्तुं योग्यं। दुस्तरं सागरं समुद्रं तितीर्षुः यस्मि, तर्तुम् इच्छो यस्मि तितीर्षामि। केन? उडुपेन। उडुपः कोलः चर्मबद्धः वंशपात्रविशेषः। चर्मणा बद्धः वंशपात्रविशेषः विशेषः। तेन उडुपेन अतिक्षुद्रया नौकया अहम अज्ञानात् दुस्तरं सागरं तितीर्षुः अस्मि। अत्र तितीर्षुः इति सन्नन्तः सनासंस भिक्षुः इति उप्रत्ययः कृत प्रत्ययः। तस्य कृदन्तस्य तितीर्षुः इति पदस्य योगेपि कर्तृकर्मणोः कृति इत्यनेन सागरस्य तितीर्षुः इति षष्ठी न लोकाव्यय निष्ठा खलर्थ तृणाम इत्यनेन षष्ठ्याः निषेधात्। अयम् अस्य पद्यस्य अर्थः। अत्र उक्तम् मत्कर्तृकम् उडुपकर्णकम् दुस्तर सागर कर्मक तरणम
अथवा तरणस्य इच्छा, मतकर्तृकस्य अथवा मतकर्तृकस्य दुस्तर सागर कर्मकस्य उडुपकरणकस्य तरणस्य इच्छा इति एकः वाक्यार्थः वर्तते। पदसमूह रूपवाक्यबोध्यः अयम् एकः वाक्यार्थः। अत्र अपरः वाक्यार्थः क्व सूर्यप्रभवो वंशः इत्यादि कथनेन कल्प्यते। अल्प विषयक मति करणकम रघुवंश सूर्य प्रभव रघुवंश कर्मकम मतकर्तृकम यत वर्णनम तस्य इच्छा, अर्थात मया अल्प विषयया मत्या सूर्य प्रभवस्य वंशस्य वर्णनस्य इच्छा इति एकः प्रस्तुतः वाक्यार्थः अत्र कल्पनीयः। अत्र द्वयोः वाक्यार्थयोः अभेदः प्रतीयते। मतकर्तृकस्य स्वल्प विषयक मतिकरणकस्य सूर्य प्रभव वंश कर्मकस्य वर्णनस्य या इच्छा अस्ति सा इच्छा मतकर्तृक दुस्तर सागर कर्मक उडुपकरणक तरणस्य इच्छा वर्तते। अर्थात मया रघुवंश वर्णनस्य इच्छा उडुपेन समुद्र तरणस्य इच्छा अस्ति। एवं द्वयोः इच्छयोः अत्र अभेदः प्रतीयते। द्वयोः वाक्यार्थयोः अत्र अभेदः, सो भेदः बाधितः वर्तते। यतो हि प्रकरणं सूर्यवंश वर्णनस्य अस्ति, उडुपेन समुद्रतरणस्य प्रसंगः अत्र नास्ति। अतः द्वयोः वाक्यार्थयोः योत्र अभेदरूपः संसर्गः स बाधितः। मतकर्तृक समुद्र कर्मक उडुपकरणक तरणेच्छा भिन्ना वर्तते,
मत कर्तृक सूर्य वंश कर्मक अल्प विषय मति करणक वर्णनेच्छा एवं अप्रस्तुतः जः समुद्र तरणेच्छा रूपः वाक्यार्थः तस्य प्रस्तुतेन सूर्यवर्णन रूपवाक्यार्थेन सूर्यवर्णनेच्छा रूपवाक्यार्थेन वा अभिन्नः नास्ति। न हि कालिदासः इदानीम् उडुपं गृहीत्वा समुद्रं दुस्तरं तितीर्षति तर्तुम् इच्छति। अतः अभेदः बाधितः तर्हि बाध्यमानः अयम् अभेदः द्वयोः वाक्यार्थयोः अभेदः उपमायाः बोधकः भवति। तर्हि उपमायाम् अत्र पर्यवसानं भवति स्वल्प विषयया विद्या स्वल्प विषयया मत्या सूर्यवंश वर्णनम उडुपेन दुस्तर समुद्र तरणम इव वर्तते। एवं उपमायाम् अत्र पर्यवसानं भवति विशाल सूर्य वर्णनेच्छा मत समवेता जा वर्तते। विशाल सूर्य प्रभव वंश वर्णनेच्छा सा उडुपकरणक दुस्तर सागर तरणेच्छा इव अस्ति इति उपमायां पर्यवसानम्। एवं यत्र द्वयोः वाक्यार्थयोः सम्बन्धः अनुपपद्यमानः उपमायां पर्यवस्यति तत्र निदर्शना। अत्र वाक्यार्थ गतायता एषा निदर्शना वर्तते। यतो हि वाक्यार्थयोः अभेदः यत्र अनुपपन्नः सन् उपमायां पर्यवस्यति। इदं पद्यं कुवलयानन्दे ललितालंकारस्य प्रकरणे उद्धृतम्। कुवलयानन्दकारः अप्पय दीक्षितः अत्र ललितालंकारं कथयति। तन्मते ललितालंकारः तत्र भवति यत्र अप्रस्तुतः अर्थः शब्दतः उक्तः भवति, किंतु प्रस्तुतः अर्थः शब्दतः उक्तः न भवति, प्रकरणवशात् प्रतीयते। तत्र द्वयोः सम्बन्धः अनुपपद्यमानः उपमायां पर्यवस्यति। अत्र क्व सूर्यप्रभवः वंशः इति पद्ये अप्रस्तुतः यः वाक्यार्थः वर्तते समुद्र तरण रूपः वाक्यार्थः स समुद्र तरण रूपः अप्रस्तुतः वाक्यार्थस्तु उक्तः, किंतु रघुवंश वर्णन रूपः वाक्यार्थः शब्दतः न प्रतिपादितः, भंग्या प्रतिपादितः कि क्व सूर्य प्रभवः वंशः। अत्र यभिधया अर्थः अयमेव भवति, सूर्य प्रभवस्य वंशस्य
अल्प विषयायाः मम मतेश्च महदन्तरम वैषम्यं वर्तते। एतावानेव अत्र वाक्यार्थः अस्ति। किंतु अनेन वाक्यार्थेन प्रस्तुतः वाक्यार्थः कल्प्यते कि अल्प विषयया मत्या सूर्य प्रभव वंश वर्णनम इति वाक्यार्थः कल्पनीयः भवति। शब्दतः उपात्तः नास्ति। यत्र तु शब्दतः द्वयोः उपादानं तत्रैव निदर्शना, अत्र तु ललितालंकारः। यथा वर्तते एकं पद्यं वर्तते यत् त्वत्पादनखरत्नानां यदलक्तकमार्जनम् इदं श्रीखण्डलेपेन पाण्डुरीकरणं विधोः। कश्चित् नायकः नायिकां कथयति कि जह कश्चित् तव पादनखरत्नानां रत्नसदृशानां तव चरणनखानाम् अलक्तेन मार्जनं वर्तते, अलक्तेन अलंकरणं यत् वर्तते तत् श्रीखण्डलेपेन विधोः पाण्डुरीकरणं वर्तते, चन्द्रस्य श्वेतीकरणं वर्तते। तव पादनखरत्नेभ्यः अलक्तकस्य महार्बबर इति उच्यते। तत् अर्हि अलक्तकस्य यत् मार्जनं वर्तते, शोधनं यत् वर्तते, अपसारणं तव नखाः वस्तुतः चन्द्रतुल्यत्वेन शुभ्रवर्णाः किन्तु अलक्तकरागेण रञ्जिताः सन्ति। अतः अलक्तकस्य मार्जनं यत् वर्तते तत् चन्द्रात्, चन्द्रस्य श्रीखण्डलेपेन पाण्डुरीकरणं वर्तते। चन्द्रे श्रीखण्डस्य लेपः एव त्वत्पादनखरत्नानाम् अलक्तकमार्जनम् अस्ति। अत्र द्वयोः पादनखरत्नानाम् अलक्तकमार्जनम् इति प्रस्तुतः वाक्यार्थः। श्रीखण्डलेपेन चन्द्रस्य पाण्डुरीकरणं श्वेतीकरणम् अप्रस्तुतः वाक्यार्थः। अत्र द्वयोः वाक्यार्थयोः अभेदः निष्पन्नः उपमायां च पर्यवसानं भवति। त्वत्पादनखरत्नानाम् अलक्तकमार्जनं श्रीखण्डलेपेन विधोः पाण्डुरीकरणम् इव वर्तते। अत्र द्वयोः वाक्यार्थयोः शब्दतः उपादानं वर्तते। अत्र तु प्रस्तुतः सूर्यवंशवर्णनरूपः वाक्यार्थः अर्थतः प्रतीयते। यतो हि पूर्वार्धवाक्यार्थेन केवलं सूर्यप्रभववंशस्य अल्पविषयायाः मतेश्च वैषम्यं प्रतिपाद्यते, भेदः प्रतिपाद्यते।
शब्द बोध्यः यत्र भेदः एव वर्तते वाक्यार्थः कल्पनीयः। अतः अत्र ललितालंकारः अप्पय दीक्षितेन प्रतिपादितः। किंतु काव्यप्रकाश टीकाकाराः वदन्ति यत् आर्थी निदर्शना एषा वर्तते। ललितालंकारः पृथक् रूपेण न स्वीकरणीयः, एषा आर्थी निदर्शना। यत्र द्वयोः वाक्यार्थयोः शब्दतः उपादानं शब्दतः एव बोधनम् अभिधा प्रयोज्य बोध विषयत्वं द्वयोः वाक्यार्थयोः भवति, तत्र शाब्दी निदर्शना एषा तु मम्मटेन आर्थी निदर्शना उक्ता। अतः अर्थतः प्रस्तुतस्य वाक्यार्थस्य प्रतीतोऽपि निदर्शना एव वर्तते इति ललितालंकारः पृथक् रूपेण न स्वीकरणीयः। एतदेव अग्रे मम्मटेन उच्यते अत्र उडुपेन सागर तरणम् इव मनमत्या सूर्यवंश वर्णनम् इति उपमायां पर्यवस्यति। एवं अत्र द्वयोः वाक्यार्थयोः अनुपपद्यमानः अभेदः आरोपितः अभेदः उपमा परिकल्पकः भवति, अतः निदर्शना वर्तते। पुनः पदार्थगतां निदर्शनाम् उदाहरति। उदयति विततोर्ध्वरश्मिरज्जौ अहिमरुचौ हिमधाम्नि याति चास्तं वहति गिरिरयं विलम्बि घंटाद्वय परिवारित वारणेन्द्र लीलाम्। अयं श्लोकः शिशुपाल वधे रैवतक पर्वतस्य वर्णनं करोति। रैवतक पर्वतः अतीव उन्नतः मन्ये चंद्रस्य सूर्यस्य च यत् स्थानम् आकाशे वर्तते तस्मादपि स्थानात् ऊर्ध्वं वर्तते, ऊर्ध्वस्थः वर्तते रैवतक पर्वतः। अतः पूर्णिमा तिथौ दृश्यते पूर्वस्यां दिशि सूर्यः उदेति, पश्चिमायां दिशि चंद्रः अस्तम एति। तदानीम् आकाशे सूर्याचंद्रमसोः द्वयोः उपस्थितिः भवति। पूर्व दिशः सूर्यस्य किरणरूपाः रज्जवः अर्थात किरणाः रैवतक पर्वतस्य मध्ये पतन्ति। एवं पश्चिमायाः दिशः चंद्रस्य किरणाः पतन्ति। अतः माघेन कल्पना क्रियते यत् एतौ सूर्याचंद्रमसौ घंटे स्तः ताभ्यां
निःसरन्तः किरणाः रज्जवः सन्ति। तो यथा कस्यचित् महतः गजस्य पृष्ठस्य उपरि रज्जुभिः घण्टाद्वयं बद्धं भवति, तत् घण्टाद्वयम् उभयतः लम्बमानं भवति। वामभागे दक्षिणभागे च 2 घण्टे रज्जुबद्धे 2 घण्टे यथा लम्बेते, तथैव रैवतक पर्वतस्य उभयतः किरण रूप रज्जु बद्धे सूर्या चंद्रमो रूपे घंटे लंबेते इति भावार्थः वर्तते। अत्र उक्तं वर्तते अयं गिरिः वहति धारयति। किं धारयति? तो विलंबी घंटाद्वय परिवारित वारणेन्द्र लीलाम्। विलंबिनी अवलंबमाने ये घंटे स्तः तयोः घंटयोः, अर्थात घंटा इति स्त्रीलिंगे वर्तते, अतः विलंबिन्यौ अवलंबमाने ये घंटे तयोः यत् वर्तते द्वयम् तेन परिवारितः परिवेष्टितः यः वर्तते वारणेन्द्रः, वारणानाम् इंद्रः गजेन्द्रः, तस्य लीलां शोभां धारयति। उभय पार्श्व लंबमान घंटाद्वय शोभमान गजेन्द्रस्य शोभाम् अयं गिरिः वहति। कदा? तर्हि उच्यते उदयति। उदयति इति सप्तम्यन्तं वर्तते। उद उपसर्गः ईन कटि इत्यत्र प्रश्लिष्टः यः ईकारः गत्यर्थः धातुः ईकारः, तस्य सत्री प्रत्ययान्तं रूपं वर्तते अयत। तो अयति इति सप्तमी वर्तते। अयगतौ इति यः धातुः स तु आत्मनेपदी, अतः उदयमाने इति स्यात्, सानच् स्यात्, सत्री प्रत्ययः ततः न संभवति। अतः अत्र टीकाकृद्भिः बहुविचारितं व्याकरण दृष्ट्या वर्तते कि चक्षिंगः ङित्करणात् आत्मनेपदम् अनित्यम्, अतः अयगतौ इति धातोः एव रूपं वर्तते। तत्र चांद्र व्याकरण पक्षः प्रस्तूयते। चांद्रमते सर्वे धातवः उभयपदिना भवन्ति, यतः उदयति इति प्रयुक्तम्। चांद्रादयस्तु मन्यन्ते सर्वस्मात् उभयं पदम्। किंतु पाणिनीय मतेन समाधानम् इन किट कटी गतौ इत्यत्र कटी इत्यत्र ई धातुः प्रश्लिष्टः वर्तते गत्यर्थकः, स तु परस्मैपदी अस्ति। अतः अयति इति रूपं तस्य सत्रन्तं रूपं यदस्तु तो उदयति उदयं प्राप्नुवति। कस्मिन्? तो अहिम रुचौ। अहिमाः
उष्णाः सन्ति रुचयः कान्तयः यस्य स अहिमरुचिः सूर्यः। तो सूर्ये उदयति सति, कीदृशे सूर्ये उदयति सति, तो विततोर्ध्वरश्मि रज्जौ वितताः विस्तीर्णाः तन विस्तारे इति धातोः त प्रत्ययः, तो वितताः विस्तीर्णाः ऊर्ध्वाः ऊर्ध्वदेशस्थाः रश्मयः एव किरणाः एव रज्जवः यस्य स विततोर्ध्वरश्मि रज्जुः तस्मिन् विततोर्ध्वरश्मि रज्जौ अहिमरुचौ उदयति सति, सूर्ये उदयति सति। यस्य सूर्यस्य विस्तीर्णाः ऊर्ध्वदेशस्थाः रश्मयः एव रज्जवः सन्ति। अत्र रूपकं भवति रश्मि रूप रूपाः रज्जवः यस्य स पुनः याति या प्रापणे इति शत्रि प्रत्ययान्तं गच्छति यान यान्तो यान्तः याति, तो अस्तम याति अस्तम गच्छति सति। कस्मिन् तो हिमधाम्नि हिमं वर्तते धाम तेजः यस्य स हिमधामा, तो हिमधामा चंद्रः, तो हिमधाम्नि चंद्रे अस्तम गच्छति सति। अयम विलंबि घंटाद्वय परिवारितस्य वारणेन्द्रस्य गजेन्द्रस्य लीलाम अयम गिरि बहति। एतत् श्लोक वशादेव माघस्य उपाधि घंटा माघ इति जातः। अत्र उच्यते अयम गिरिः पर्वतः घंटाद्वयबद्धस्य लंबमान घंटाद्वय शोभितस्य गजस्य गजेन्द्रस्य लीलां वहति, सौंदर्यं शोभां वहति। अत्र लीला पदस्य जः अर्थः सोऽर्थः पदार्थः वर्तते, एकस्य पदस्य अर्थः तस्य विलंबि घंटाद्वय परिवारित वारणेन्द्र लीला इति समस्तं यत् पदं वर्तते तस्य यः अर्थः वर्तते तस्य संबंधः गिरिना उच्यते कि बहति धारयति। तर्हि अन्यस्य लीलायाः अन्येन धारणं न संभवति। यस्य यत् सौन्दर्यं भवति स तत् सौन्दर्यं स्वयमेव धारयति इति प्रसिद्धं वर्तते। तर्हि गजेन्द्रस्य लीलां गजेन्द्रः एव धारयितुं शक्नोति। अन्यस्य गजेन्द्रस्य लीलां अयं रैवतकः कथं वोढुं शक्नोति। एवं गजेन्द्र लीला कर्मक वहन कर्तृत्वं पर्वते बाधितं वर्तते।
स्वलीला कर्मक धारणम तु संभवति, कि पर्वतः स्वलीलां धारयति, सम्यक् वर्तते, स्वगतं सौन्दर्यं धारयति, तस्वनिष्ठ सौन्दर्य वहन कर्तृत्वं तु पर्वते भवति। किंतु गजेन्द्रनिष्ठ सौन्दर्य वहन कर्तृत्वं न संभवति। अतः अत्र संबंधः लीलायाः, लीला पदार्थस्य, तादृश समस्त पदार्थस्य गजेन्द्रेण सह पर्वतेन सह संबंधः अनुपन्नः वर्तते। अतः यत्र उपमायां पर्यवसानं भवति, कि अर्थात गजेन्द्रस्य या लीला भवति तादृशीम् एव लीलाम् अयं पर्वतः बिभर्ति। अत्र पदार्थद्वय संबंधः, तादृश समस्त पदार्थः यः वर्तते गजेन्द्र लीला, तस्य पर्वतेन सह संबंधः उक्तः स न संभवति। अतः गजेन्द्रस्य लीलाम् इव लीलां धारयति। अत्र उपमायां पर्यवसानं भवति। अत्र कथम अन्यस्य लीलाम् अन्यः वहति इति तत्सदृशीम् इति उपमायां पर्यवसानं भवति। एषा निदर्शना मालारूपा अपि भवति। एकः वाक्यार्थः, एकः पदार्थः वा भवति प्रस्तुतः, तत्र अनेकेषाम् अप्रस्तुतानां पदार्थानां वाक्यार्थानां वा अभेदः आरोप्यते। सोनुपपद्यमानः आरोपः सादृश्ये पर्यवस्यति। कश्चित् वदति दोर्भ्यां तितिर्षति तरंगवती भुजंगम आदातुमिच्छति करे हरिणांक बिंबम मेरुम लिलंघयिष्यति ध्रुवमेव मेष देव यस्ते गुणान् गदितु मुद्यममादधाति। कश्चित् चाटुकारः राजानं स्तौति कि हे राजन् त्वयि अनन्ताः गुणाः सन्ति। अतः यः कश्चिदपि ते गुणान् गदितुं स्पष्ट रूपेण वक्तुं गदव्यक्तायां वाची व्यक्त रूपेण वर्णयितुं यः उद्यमम् आदधाति, यः यत्नं करोति, स पुरुषः किं करोति? सः दोर्भ्यां बाहुभ्यां तितिर्षति तर्तुम इच्छति किम? तो तरंगवती भुजंगम। तरंगवती उच्यते नदी, तो तरंगवतीनां यः भुजंगः, भुजंग शब्देन अत्र उपपतिः यः सागरः वर्तते, स सागरं दोर्भ्यां तर्तुम इच्छति। एवं स पुरुषः करेण हरिणांक बिंबम, चंद्रस्य बिंबम आदातुम इच्छति, ग्रहीतुम इच्छति। एवमेव स मेरु पर्वतम लिलंघयिष्यति, लंघयितुम इच्छति। एवं यत् किंचित पुरुष कर्तृकम, यत्
त्वद्गुण कर्मक कथनो द्यमाधानम वर्तते तत् वस्तुतः बाहुभ्याम समुद्रस्य तरणं वर्तते, करेण चंद्रबिंबस्य ग्रहणं वर्तते, एवं मेरोः लंघनं वर्तते। सर्वत्र तितीर्षति इत्यत्र इच्छा वर्तते, अतः यत्र उद्यमम् आदधाति इत्यनेन इच्छा एव विवक्षिता वर्तते। प्रस्तुतः वाक्यार्थः वर्तते त्वया केनचित् कविना तव गुणानां वर्णनस्य इच्छा या वर्तते, सा इच्छा बाहुभ्यां समुद्रतरणस्य इच्छया अभिन्नायस्ति, करेण चंद्रबिंबग्रहणस्य इच्छया अभिन्नायस्ति, मेरुपर्वतस्य लंघनस्य इच्छया अभिन्ना वर्तते। यत् किंचित कविकर्तृक त्वद्गुण कर्मक वर्णनेच्छा बाहुकरणक समुद्र तरणेच्छा इव करकरणक चंद्रबिंब ग्रहणेच्छा इव एवं मेरु कर्मक लंघनेच्छा इव वर्तते। एवं अत्र उपमायां पर्यवसानं भवति। त इत्यादौ मालारूपापि एषा द्रष्टव्या। केनचित् कविना त्वद्गुणानां वर्णनस्य इच्छा इति एकः वाक्यार्थः वर्तते। प्रस्तुतः वाक्यार्थः तत्र त्रयः वाक्यार्थाः ये सन्ति तेषाम् अभेदः आरोपितः। सो भेदः अत्र प्रकरणवशात् बाधितः वर्तते। यतो हि कश्चित् यः पुरुषः तव गुणान् वर्णयितुं प्रवृत्तः या उद्यमं तव गुणान् वर्णयितुम् इच्छति, स पुरुषः वस्तुतः बाहुभ्यां समुद्रं तर्तुं नेच्छति, करेण चंद्रबिंबं धर्तुं नेच्छति, मेरुं न लंघयितुम् इच्छति। अतः अस्मिन् पद्ये पादत्रय प्रतिपादितानां वाक्यार्थानाम् अत्र अभेदः यः प्रतीयते सो भेदः इह बाधितः वर्तते। और उपमायां पर्यवसानम् अत्र एकस्मिन् प्रस्तुते वाक्यार्थे अन्येषां वाक्यार्थानाम् आरोपः अभेदः कृतः वर्तते। एवं काव्यप्रकाशकारः निदर्शनाम् उक्तवान्। वाक्यार्थ निदर्शना पदार्थ निदर्शना यथा वारणेन्द्र लीलाम् इत्यत्र पदार्थ निदर्शना। और एषा निदर्शना वाक्यार्थ निदर्शना मालारूपा भवति। तस्याः उदाहरणं दत्तं। पदार्थ निदर्शनायपि मालारूपा
संभवति अथवा न संभवति इति तु नोक्तम्। ईसा जा निदर्शना वर्तते सा उच्यते असंभवद वस्तु संबंधा। अत्र वस्तुनोः संबंधः असंभवन् भवति, अनुपपद्यमानः भवति। तो अनुपपद्यमान वस्तु संबंधा एता असंभवद वस्तु संबंधा निदर्शना अस्ति। पुनः अपरा निदर्शना संभवद वस्तु संबंधा भवति। तस्याः अपि उदाहरणम् अग्रे प्रतिपादितं वर्तते। स्वस्व हेत्वन्वयस्य उक्तिः इत्यादि। एतद् विषये पुनः आगामिने दिने प्रतिपादयिष्यते। अद्य एतावदेव।